नमस्ते प्रिय प्रेक्षकाः। अत्र मेल्पतूर् नारायणभट्टतिर्यः नारायणीयाद् भक्तिप्रार्थना नाम तृतीयदशकाद् समुद्धृतः पञ्चमः श्लोकः अहमत्र अवतारयामि। भवद्भक्तिः स्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघं न खलु हृदि सन्देहगणिका न चेद्व्यासस्योक्तिः तव च वचनं नैगमवचो भवेन्मिथ्या रथ्या पुरुषवचन प्रायमखिलम्। अथ श्लोकस्य पदच्छेदः भवद्भक्तिः स्फीता भवतु मम सा एव प्रशमयेत् अशेषक्लेशौघं न खलु हृदि सन्देहगणिका न चेत् व्यासस्योक्तिः तव च वचनं नैगमवचः भवेद् मिथ्या रथ्या पुरुषवचनप्रायम् अखिलम्। अथ अन्वयः मम भवद्भक्तिः स्फीता भवतु सा एव अशेषक्लेशौघं प्रशमयेत् हृदि सन्देहगणिका न खलु न चेद् व्यासस्य उक्तिः तव वचनं नैगमवचः च अखिलं रथ्यापुरुषवचनप्रायं मिथ्या भवेत्। अथ सारांशः भवद्भक्तिः मयि वर्धितरूपेण सम्भवतु सा भक्तिश्च मम सर्वान् अपि आमयक्लेशान् शामयतु। मम सन्देहः नास्ति। यदि न सम्भवेत् तर्हि व्यासमुनेः वाक्यं गीतादीनां भवद्वचांसि वेदवाचश्च नीचानां वाक्यानिवत् अर्थशून्यानि भवेयुः। धन्यवादः।